शंकरार्भाव शूलवाणीर्भाव खट्वाग्निर्भाव विश्वल्लभार्भाव सुपिष्टार्भाव विकाराधार्भाव श्रीकंठार्भाव भक्तवत्सलार्भाव भवार्भाव शर्वार्भाव त्रयोदशार्भाव शितिकंठार्भाव शिवा प्रियार्भाव उग्रार्भाव कपालिर्भाव काबारिर्भाव दकासुर सूत्रार्भाव गंगाधरार्भाव ललाटाक्षर्भाव कालकालार्भाव कृपाधीर्भाव भीमार्भाव परुषहस्तार्भाव मृगवाणेर्भाव जिनाधरार्भाव गैरास्वास्तिर्भाव कौजनेर्भाव कठोरार्भाव त्रिवराधिकार्भाव शांगार्भाव शुभारूढ़ार्भाव पुष्पोधुरिता विग्रहार्भाव सावप्रियार्भाव सर्वभयार्भाव त्रयमूर्तयोडीश्वरार्भाव सर्वज्ञार्भाव परमात्मेर्भाव सौ सूर्याग्निलोचनार्भाव अभिषेको सौभार्भाव चमुत्रार्भाव तिरो रुद्रस्य स्वतिरो उग्रस्य स्वतिरो भीमस्य स्वति महतो देवस्यवत्यैर्वः प्रकृतिर्वः विकृतिर्वः विद्यार्वः सर्वभूतहितप्रदायर्वः श्रद्धार्वः विभूतिर्वः सर्वप्यर्वः परमात्मिकार्वः सोमसूर्यार्वः सोमार्वः प्रकृतिर्वः विकृतिर्वः विद्यार्वः सर्वभूतहितप्रदायर्वः श्रद्धार्वः विभूतिर्वः स्वरूप्यर्वः परमात्मिकार्वः वाचीर्वः पद्मालयार्वः पद्मार्वः शुचिर्वः स्वाहार्वः स्वधार्वः सुधार्वः धन्यार्वः हिरण्यर्वः लक्ष्मीर्वः नित्यपुष्टार्वः विभावर्यर्वः दित्यर्वः दित्यर्वः दीप्तार्वः सुधार्वः सुधारण्यर्वः कमलार्वः कान्तार्वः कामाक्षर्वः क्रोधसंभवार्वः अनुग्रहप्रदार्वः बुद्धिर्वः अनघार्वः हरिवल्लभार्वः शोकार्वः मृतार्वः दीप्तार्वः लोकशोकविनाशिनीर्वः धर्मनिर्यार्वः करुणार्वः लोकमात्रेर्वः पद्मप्रियार्वः पद्महस्तार्वः पद्माक्षिर्वः पद्मसुन्दर्यर्वः पद्मोद्भवार्वः पद्ममुखेर्वः पद्मनाभप्रियार्वः रवार्वः पद्मबालाधरार्वः देव्यर्वः पुण्यगन्धार्वः सुप्रसन्नार्वः प्रसादाभिमुख्यर्वः धूरसि धूर्वधूर्वदद्धूर्वतयोस्माद्धूर्वति तद्धूर्वयं वयं धूर्वामस्तद्देवानामसि वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः संविदः आग्रैः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि बलाढ्वा धूपाग्रापयामि बलप्रसाराढ्वा साज्यं त्रिवर्तसंयुक्तं बन्धिना योजितं प्रियगृहाणमग्रदीपं त्रैलोक्यद्विरावः भक्त्यादीपं प्रेक्षामि देवाय प्रवाप्ते त्राहि मातृकाध्वरादितीर्ज्योतिर्नमोऽस्तु ते प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धा आचमनीयं समर्पयामि सर्वभूतदमनाढ्वा सत्यस्काल नैवेद्यं दद्यात् अन्नपतेन्नस्य नो देह्यलमीवस्य शुष्मिनः प्रप्रदातारन्तारिष ऊर्जन्नो देहिद्विपदे चतुष्पदे ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् सत्यन्वर्तेन वरिहिञ्जामि अमृतमस्तु अमृतो मस्तरणसी उमापार्थेश्वर स्वामिः सत्यस्काल नारिकेलशकलान् निवेदयामि ॐ प्राणाय स्वाहा ॐ वाराय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा मध्ये मध्ये उदकपानीयं समर्पयामि अमृतापिधानमसि उत्तराभूषं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि मुखे आचमनीयं समर्पयामि मनोन्मनाय नमः पूगीफलैश्च कर्पूरेण नागवल्लीदलैर्तं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां मनोन्मनाय नमः ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्धा आचमनीयं समर्पयामि अघोरेभ्य इति नीराजनम् त्रयम् ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तोत्ररूपेभ्यः उमाकान्ताय कान्ताय कान्तार्थप्रदायिने विजयाय मल्लिकाधाय मङ्गलम् कर्पूर आनन्दमङ्गलदिव्यनीराजयामि नीराजनानन्दशुद्धा आचमनीयं समर्पयामि रक्षाधारयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः स्वाहाय नमः सवित्राय नमो बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्त्रुतरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शुभो मेस्तु सदा शुभो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्युवार्धिभिः तन्नो दुर्गिः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वाग्दैव्यै विद्महे
प्रबन्धुषो तेषां हृदय मे निःश्वासो दौर्मनस्य जजाजते सरोमि किं मार्कण्डेयमुवाचा समाधिर्नाम वैश्योजो सदमाध्यवसन्तमः राजोवाच दुःखादिजन्मे मनसः स्वचित्तायत्ततां विना ज्ञानदोपयदाज्ञस्य गमेतन्मुनिसत्तमा अजिन्त्यजगतं पुत्रे तारेर्भृत्यस्ततोऽज्ञतः सञ्चिक्तस्तेजहार्दी तथाप्यते मेतदाप्यत्यन्तदुःखितो दुष्टदोषेण विषये ममत्वा कृष्टमानसो तन्त्यमेतन्महाभागजन्मोः ज्ञानिरोदमी ममास्य च भवत्येषा विवेकान्धस्य मूढता ज्ञानमस्ति समस्तस्याजिन्दोर्विषयगोचरे विषयाश्च महाभागयान्ति चैवं पृथक् पृथको दिवान्धा प्राणके चित्रात्रावन्तास्तनामरे केचिद्दिवादधारात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानदोमनजाः सत्यं किन्तु ते न हि केवलं ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां चेत्तेषां तुल्यमन्यत्तदोभयोः ज्ञाने विशदपश्येतान् पतङ्गान् चावचञ्जुषोक्षात्तान् मोहात् पीड्यमानानपेक्षुधा मानुषामनजं व्याघ्रसाभिलाषास्तुतान् प्रति लोभात् प्रत्युपकाराय नन्वेदां किन्न पश्यसि तथापि मतावर्ते मोहकर्ते निपातिताः माया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पदे महामया हरेश्चैषादया सम्मोह्यते जगतो ज्ञाननामविजेतां श्रीदेवी भगवती हि सा नानाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वं जगते चराचरम् सैषा प्रसन्ना वरदान्द्रणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवत्कायि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मा स्याच्च किन्द्रिया यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा सर्वं श्रोत्रमिच्छामि त्वत्तो ब्रह्मपिताम्बरा ऋषिरुवाच विद्येव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयितां मम देवानाङ्कारकसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकां नवीकृते आस्तीर्यशेषमभजत्कल्पां ते भगवान् प्रभुः तदा तावसुरो घोरौ विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तं ब्रह्माणमुद्यतौ सनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरोचोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदये स्थितः बोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितितं बाधकारिणीं निद्रां भगवतीं विष्णोरुतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि षट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये धृतामात्रात्मिका स्थिता अर्थमात्रा स्थिता नित्या यानुच्चार्या विशेषतः तमेव सन्ध्या सावित्री त्वन्देवि जननी परा त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वमस्थितिरूपा च पालने तथा संहृतरूपां ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणां त्वं श्रीस्त्वमीश्वरी त्वं हरीस्त्वं बुद्धिर्बोधलक्षणा लज्जापश्चिस्तथा तुष्टिः शंशान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गजनी चक्रिणी तथा सिंहिनी चापिने बाणभुषुण्डी परिघायुधा सौम्या सौम्यतराशिरसौम्येभ्यस्त्वति सुन्दरी रामराणां परमात्ममेव परमेश्वरी किञ्चिक्किञ्चिक्वचित्वस्वसरदत्वाखिलात्मिके अस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यात्तया जगत्स्रष्टा जगत्पात्येत्ययो जगत् सोमेन्द्रावशं नेकस्त्वां स्तोत्रमहेश्वरः विष्णुशरीरग्रहणमहमीशानयेव च कारितास्तयदोदस्ताङ्गस्तोतं शक्तिमान् भवेत् सात्त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता हेतो दुरादर्शावसरो मधुकैटभो प्रबोधञ्च जगत्स्वामी वीर्यता मत्स्यतो लघो बोधश्चक्रितामस्य हन्तुमेतो महासुरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा प्रबोधनार्थाय हन्तुं मधुकैटभो नेत्रास्य नासिका हृदयेभ्यस्ततो रसा निर्गम्य दर्शनेतस्थौ ब्रह्मणो व्यक्तजन्मनः उक्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः शयना ततः सततुषे च तौ मधुकैटभो दुरात्मा नामदैवीर्यपराक्रमो क्रोधरक्ते क्षणावत्तं ब्रह्माणं जनितोद्यमौ समुत्थाय तदस्ताभ्यां युधे भगवान् हरिः चमर्चतहस्राणि बाहुप्रहरणो विभुः तावन्निर्बलोन्मत्तो महामाया विमोहितौ उक्तवन्तो वरोस्मत्तो वृगितामिति केशवम् भगवानुवाच भवेतामद्य मे तुष्टौ मम वध्याबुभावपि किमन्येन वरेणातयेतावद्धिव्रतं मया ऋषिरुवाच
पञ्चिताभ्यामिति तथा सर्वमापोमयं जगत् विलोक्यताभ्यां गजितो भगवान् कमलेक्षणः आवाञ्जेन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छन्ने जगनेशनसीतयो एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावस्या देव्यास्तु भूय शृणु वदामि ते ऐं ॐ जय जय श्रीमार्कण्डेयपुराणे सामन्निके मन्वन्तरे देवी माहात्म्ये प्रथमः जगदम्बार्पणमस्तु अस्य श्री मध्यमचरित्रस्य विष्णुऋषिः पुष्टिच्छन्दः श्रीमहालक्ष्मीर्देवता दुर्गाबीजं शाकम्भरी शक्तिः वाजिस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थे जपे विनियोगः ध्यानम् अक्षत्रपरशोकदेशकुलजं पद्मं धनकुर्लिका दण्डं शक्तिमसिञ्च जन्मजनदण्डं सुधाभाजनं शूलं पाशसुदर्शने च तदधीं हस्ते प्रवालं प्रभा सेवे श्रीमवर्धिनी नः महालक्ष्मी सरोजस्थिता ॐ नमश्चण्डिकायै ॐ ह्रीं ओं देवासर्वभूत्युद्धं पूर्णमब्धिषतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे महावीरैर्देवसैन्यं पराजितं चित्वा च सकला देवानिन्द्रोऽधोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्रैत्रेष गरुडध्वजौ महिषासुरदेष्टितं त्यजजाकरयामास देवामनोविस्तरम् सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषाञ्जाधिकारान् स स्वयमेवाधितिष्ठति निराकृताः सर्वे तेन देवगणाभुवि विचरन्ति यथामध्यामहिषेणुतरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्नास्मावधस्तस्य विचिन्त्यताम् निशम्य देवानां वचांस्य मधुसूदनः चकारकोपं शम्भुश्च मृगुणीकुटिलानरौ ततोऽतिकोपपूर्णस्य चिक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं समहत्ते च तच्चैक्यं समगच्छता अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नानि व्याप्तलोकत्रयन्विषा यदभूच्छां भवन् तेजस्तेनाजायत तन्मुखं याम्येन च भवन् केशा बाहवो विष्णुतेजसा मध्यमैन्द्रेण च भवतु वारुणेन च जग्घोरुर्दम्नस्तेजसा भवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका सम्भूता प्राजापथ्येन तेजसा नयनत्रयज्जग्ने तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिवा देवानां तेजोराशिसमुद्भवा तां विलोक्यवदं प्राप्रपरामहिषान्तिता शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः वर्णं शक्तिं ततो तस्ये हुताशनः मारुतो दत्तवांश्चापं पाण्डपूर्णे तदेषुति वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् ताद्यमोदण्डं पाशं चापवदर्तनौ प्रजापतिश्चाक्षमालां ततो ब्रह्माकमण्डलौ समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालस्य दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं भारमजरे तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषो नूपुरव्यमलौ तद्वद्ग्रैवेयकमनुत्तमम् कुलेयकरन्तानि समस्ताः स्वङ्गुलीषुधा विश्वकर्मा ततो तस्मै परशुं ध्याति निर्मलम् अस्त्राण्यनेकरूपाणि तदा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरशिरसि चापराम् जलधस्तस्मै पङ्कजं चातिशोभनं हिमवान्वाहनं सिंहं दत्तानि विविधानि च ददावशून्यं सुरयापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् आहारं ततो तस्यै धत्तेयं पृथिवीमिमाम् अन्येरुपसरे देवी भूषणे राजदैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्सनमापूरितन्नभः महतापतिशब्दो महानभूतो चक्षुवः सकला लोकाः समुद्राश्च च गम्भीरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा सामोच सिंहवाहिनीम् वर्मनयश्चेनां भक्तिनं प्राप्तमूर्तयः दृष्ट्वा समस्तं संशक्तं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थरुदायुधाः आह्किमेतदिति क्रोधादाभाष्य महिषासुरः यथावततं सप्तमशेषेण सुधैर्कृतः
सददर्श ततो देवी व्याप्तलोकत्रयां त्रिषा आदाक्रान्त्यानत भवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्ज्यानिस्वनेन ताम् हस्तेन तमन्दाद्याप्यतंस्थिता ततः प्रवर्ते युद्धं तया देव्या सुरद्विषा शस्त्रास्त्रैर्बोधामुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः चामरश्चान्येश्चितरङ्गबलान्वितः तथा नामैते शत्रुरयुग्राक्षो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च निगितैरशिलोमा महासुरः वृतोर्धानां कोट्या च युद्धे तस्मिन्न युध्यता बिडालाख्ययुतानां च पञ्चाशद्भिरतायुधैः युधः सञ्जिगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तुरथानां दन्तिनां तथा युधः सञ्जिगे देव्या खड्गैः परशुभट्टिशैः केचिच्च चिक्षपुष्यक्यैः पाशांस्तथा परे खड्गप्रहारे स्थितेतां मन्त्रं वचक्रमः सापि देवी ततस्त्राणि चण्डिका लीलयैव प्रजिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरऋषिभिः जस्त्राण्यस्त्रादिजेश्वरी सोऽपि क्रुद्धो तटपटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका सद्यः सम्भूता गणाशतसहस्रशः ययुधस्ते वर्षभिर्बिन्दिपालाशिभट्टशैः नाशयन्तोऽसुरगणां देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणां शङ्खांस्तथा परे दैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास दैवान्यान् घण्टास्वनविमोहितान् विपाशेन पद्माजान्यानकर्षयतो केचिद्गुदागुदास्तेक्षे खड्गपातैस्तदर्थैः विपोथिता निपातेन गदया भविषेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः भूमो भिन्ना शूलेन वक्षसि निरन्तराशरोगेण कृता केचित्रणाजिरे येनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्छन्नाश्छन्नग्रीवास्तथा परे वेदरण्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्तपरे तेजुर्व्या महासुराः एकवाक्पक्षचरणाः केचिद्देव्या द्विधा कृताः छिन्ने पिजान्ये शिरसि पतिताः पुनरुत्थिताः देव्या गृहीत परमायुधाः नरदश्चाप्सरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्छन्न शिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः नागाश्वेरसदैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः